ॐ श्री परमात्मने नमः। ॐ नमो भगवते वासुदेवाय। अथ श्रीमद्भगवद्गीता द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्ययुष्टमस्वर्गम् अकीर्तिं करमर्जुन। क्लैव्यमास्मगमः पार्थ नैतत्य उपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वा तिष्ठ परन्तप। अर्जुनोवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन। ईशुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्षमपि ह लोके। हत्वार्थकामं स्तु गुरून्निहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयो यद्वा ययेम यदि वा न ययेयुः। जानेव हत्वा न जीविषाम स्तेव स्थिता प्रमुखे धात्र राष्ट्रः। कार्पण्यदोषो पहता स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः। यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमं त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न जोच्छैति गोविन्दम् उक्ततृष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत। सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच अशोच्यानन्नशोचस्त्वं प्रज्ञावादं सभाषते। गतासो न गतां संश नानुशोचन्ति पण्डिताः। न त्वेवाहं जातुनांसं न त्वं नेमे जनाधिपः। न चैव न भविष्यामः सर्वे वयं अतः परं। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रस्पर्शास्तु कौन्तेय शीतोष्णो सुखदुःखलः। आगमापायिनो नित्या स्तां तितिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभं। समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नाशतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टन्तो स्तोनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं। विनाशम् अव्ययस्यस्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्वगतः शरीरिणः। अनाशिनो अप्रमेयश्च तस्माद्युध्यस्व भारत। यायनं वेत्ति हन्तारं यस्यैनं मन्यते हतम्। उभौतो न विजानीतो
नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिन नित्यं च एनमजम् अव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि नैनं छिन्नन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयान्त्यापो न शोषयति मारुतः अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्योऽस्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्मादेवं विदित्वेन नानुशोचितुमर्हसि अथ चैनं नित्यं जातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवोर्मृत्युं ध्रुवं जन्म मृतस्य च तस्माद् परिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनानेव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैन्यमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चिन् देहि नित्यम् अबध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुध्य श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपर्णं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धं ईदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भवितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मत्स्यन्ते त्वं महारथः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादं स्वबहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा मुख्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभलाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगेन त्वमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणो षष्ठी प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयान् व्यवसायात्मिका बुद्धिरेकः कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो अव्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरथा पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदं क्रियाविशेषबहुलं
भोगेश्वर्यं गतिं प्रति भोगेश्वर्यप्रसक्तानं तयापहृत चेतसं व्यवसायात्मिका बुद्धिः समाधो न विधीयते। त्रैगुण्यविषया वेदा निस्त्रिगुण्यो भवार्जुन निर्द्वन्द्व नित्यसत्त्वस्थो निर्योगक्षम आत्मवान् यावनर्थ उदपाने सर्वतः सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मण्यश्च विजानतः कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफलहेतुर्भुमा ते सङ्गस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणं अन्विष कृपणः फलहेतव बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्तः पदं गच्छन्त्यनामयम् यदा ते मोहकलीलं बुद्धिर्वेतिर्तरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यश्च श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदास्तस्य निश्चला समाधावचला बुद्धि सदा योगम् अवाप्स्यसि। अर्जुनोवाच स्थितप्रज्ञः स का भाषा समाधिस्तस्य केशव स्थितद्धि किं प्रभाषेत किमासीत व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामन् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेषु निर्विघ्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवशैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतं जन्मनो नो विधीयते तदस्य हरति प्रज्ञं वायुर्नावमिबम्भसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूतानि
सा निशा पश्यतो मुनिः अपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वन् तद्वत् कामा यं प्रविशन्ति सर्वे शशान्तिमाप्नोति न कामकामी विहाय कामनिः सर्वान् पुमां सरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैन्यां प्राप्य विमुह्यति स्थित्वा सामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरिः ओं तत्सत्।